अभिवादया, अहम् रोहनः। किं भवति सङ्गणकयन्त्रतः सूचनानाम् अभिज्ञातुं कथं कुर्मः इति वक्तुं शक्नोति? किं सत्यम्? आम्, सर्वथा मम नाम गीता अस्ति। एवञ्च यथा भवान् पश्यन् अस्ति यत् मम पार्श्वे इंटरनेट सुविधायुक्तम् एकं कम्प्यूटरम् अस्ति, येन अहम् विविधाः सेवाः यथा रेल टिकटस्य आरक्षणम्, विविध सूचना ज्ञानम्, विद्युतः मोबाइल फोनस्य च विलानां निवृत्तिः, कोषात् आदान प्रदानम्, पेन कार्डम्, पासपोर्टस्य आवेदनम् इत्यादीनां सुविधाः उपलब्धयितुं शक्नोमि। किं सत्यम्? मम ग्रामतः यात्रिणः नगरं प्रति यात्रार्थं यात्रा सूचनां लब्धुं शक्यन्ते? नहि, ते नैव कर्तुं शक्यन्ते। यदि तेषां पार्श्वे सङ्गणकयन्त्राणि नैव वर्तन्ते तर्हि नैव। बहु शोभनम्, इदं तु बहु रोचकं वर्तते। मया विश्वासः यत् इदं ज्ञात्वा ते प्रसन्नाः भविष्यन्ति। आम्, सर्वथा भवान् ग्रामवासिनः अवश्यमेव कथयतु। श्रूयताम्, मम नाम रामप्रसादः अस्ति। भवती कः कः आन्लैन् सेवाः प्रदातुं शक्नोति? किं मम नगरं गमनं विनैव भवती मम विद्युत् बिल निवृत्तिः अस्मात् स्थानात् एव कारयितुं शक्नोति? आम्, सर्वथा भवान् इदं दूरगमनं विनैव स्वविद्युत् बिल निवृत्तिः इतः एव कर्तुं शक्नोति। कौतूहलेन, एवमस्ति, तदा तु मम कृते अतिसुविधाजनकं भविष्यति। किं भवती कम्प्यूटर् माध्यमेन शस्यस्य आपणमूल्यमपि कथयितुं शक्नोति? आम्, सर्वथा अहं कम्प्यूटरे इण्टर्नेट् सेवामाध्यमेन वर्तमाने शस्यमूल्यमपि कथयितुं शक्नोमि। एतत्तु अतिशयं विस्मयकरम्। किं वयं सर्वमेतत् सौविध्यं ग्रामेऽपि प्राप्तुं पारयामः? आम्, सङ्गणकयन्त्रेभ्यः ग्रामेभ्यः समुचितसूचनाः लब्धुं शक्यन्ते। मया श्रुतः यत् अधुनावधि सङ्गणकयन्त्रतः एताः सूचनाः प्राप्तुं शक्नुमः। आम् रोहन, केवलं दूरभाषयन्त्रेभ्यः अतिसौविध्ययुतानां लघुसङ्गणकयन्त्रेभ्यः अपि सूचनाः लब्धुं शक्नुमः। किं भवति लघुसङ्गणकयन्त्रेभ्यः दूरभाषयन्त्रेभ्यः कथं शिक्षामः? सर्वथा रोहनः, कृपया उपविशन्तु। अहं भवन्तं कम्प्यूटरस्य, स्मार्ट्फोनस्य, टेबलस्य च विषये अतोधिकं ज्ञापयामि। प्रथमः चरणः, वयं ज्ञानीमः यत् किं भवति सङ्गणकयन्त्रम्। कम्प्यूटरम् एकम् इलेक्ट्रोनिकं यन्त्रमस्ति यस्य उपयोगः अङ्कानां, सूचनानां च सङ्कलनार्थं, प्रसंस्करणार्थं च क्रियते। वयं किं कुर्मः? कम्प्यूटर् माध्यमेन क्रोशार्धं स्थितैः परिवारस्य सदस्यैः, मित्रैः च सह सम्पर्कः कर्तुं शक्यते। अपि च रेलटिकटस्य आरक्षणं, कोषे आदानं प्रदानं, सूचनानां सङ्ग्रहः, क्रीडाक्रीडनं, गीतश्रवणं, चलचित्रदर्शनं कर्तुं शक्यते। अधुना वयं कम्प्यूटरस्य तस्य विविधभागस्य विषये शिक्षामः। प्रदर्शितः कम्प्यूटरः भागद्वये विभाजितः भवति, हार्डवेयरः, सॉफ्टवेयरः च। कम्प्यूटरः अपि च तेन सम्बद्धम् उपकरणं हार्डवेयरः कथ्यते। कस्यचित् कार्यस्य सम्पादनाय कम्प्यूटरः निर्देशसमूहं पालयति, सः सॉफ्टवेयरः कथ्यते। किं भवत्याः अर्थः पटले सॉफ्टवेयर प्रणालीम् एताः उपलब्धाः? आम् रोहनः, सॉफ्टवेयरः कम्प्यूटर प्रोग्रामाः भवन्ति, येन वयं विभिन्नानि कार्याणि कर्तुं प्रभवामः। इदानीं विभिन्न उपकरणसन्दर्भे अवगन्तव्यं येन कम्प्यूटर निर्माणं भवति।
कम्प्यूटरस्य अत्र त्रयं भवति, इनपुट डिवाइसः, प्रोसेसिंग डिवाइसः, आउटपुट डिवाइसः। यथा ट्रैक्टर चालनाय डीजलस्य, पेट्रोलस्य वा आवश्यकता भवति, तथैव कम्प्यूटर डेटा संरक्षणाय, निर्देशाय, सूचना संकलनाय, विभिन्न कार्य संपादनाय उपकरणानाम् आवश्यकता भवति। कम्प्यूटर डेटा संरक्षणाय, निर्देशाय, सूचना संकलनाय येषाम् उपकरणानाम् प्रयोगः भवति, सः इनपुट डिवाइसः कथ्यते। एतानि चित्राणि पश्यन्तु। एतेन इनपुट डिवाइसाः सन्ति, येषाम् प्रयोगः कम्प्यूटरे भवति। एताः इनपुट डिवाइसाः अधोल्लिखिताः सन्ति, पेन ड्राइवः, माउसः, कीबोर्डः, सीडी माइक्रोफोनः। कीबोर्डः, माउसः प्राथमिक इनपुट डिवाइसः वर्तते। एतादृश्यार्थं कीबोर्ड मध्ये एताः तुल्याः। आम्, सामान्य कीबोर्डस्य बटनैः सह अत्र अंकानां विशेषः बटनः अवश्यः भवति। एतदर्थं विशिष्टाः पिञ्जाः के, किं भवती वक्तुं शक्नोति? अंक बटन साहाय्येन कैलकुलेटर समः कंप्यूटरे अंकपूर्णं भवति। नेविगेशनल बटनः मार्गदर्शक बटनः भवति, यः मॉनिटर पेज दर्शने सहायकः भवति। प्रोग्राम पेज अप बटन विषये दर्शनीयः भागः अपि च कर्सरः स्क्रीन उपरि अग्रे गच्छति। प्रोग्राम पेज डाउन बटन विषये प्रदर्शनीयः भागः अपि कर्सरः स्क्रीने पश्चात् करोति। प्रोग्रामे होम बटनः कर्सरं विषय प्रारंभे नयति। प्रोग्रामे एंड बटनः कर्सरं विषयस्य अंतिम पंक्त्योन्नयति। प्रोग्रामे एते बटनाः संपादन बटनाः भवन्ति, ये कंप्यूटरे पठनीय विषये संशोधनाय सहायकाः भवन्ति। विशेषतः लेखः संपादन प्रोग्रामेषु इन्सर्ट बटनस्य प्रयोगः कस्मिंचित् लेखे शब्द पूर्तये लेखाक्षरे शब्द पुनरलेखनाय भवति। डिलीट बटन लेख संपादन प्रोग्रामे दक्षिणतः अक्षरं नाशयति। बैकस्पेस बटनः लेखन संपादन प्रोग्रामे वामतः अक्षरं नाशयति। चत्वारः चिह्नानि एव वर्तन्ते। एते चत्वारः बटनाः दिशा निर्देशक बटनाः कथ्यन्ते। लेख संपादन प्रोग्राम कर्सरः स्क्रीने अधिकांशतः बटनः अधोभागनं नयति। अधिकांशतः लेखः संपादन प्रोग्रामे कर्सरं स्क्रीन उपरि अधः नयति। अधिकांशतः लेखः संपादन प्रोग्रामे कर्सरं स्क्रीन उपरि वामभागे नयति। अधिकांशतः लेखः संपादन प्रोग्रामे कर्सरं स्क्रीन उपरि दक्षिणभागं नयति। किं त्वं F1 तः F12 पर्यत्नं बटनान् पश्यसि? एते बटनाः फंक्शन बटनाः कथ्यन्ते। एते बटनाः कंप्यूटरः उपरि सक्रियः प्रोग्रामस्य अनुसारं निर्दिष्टाः भवन्ति, विशेषकार्यं निष्पादनाय। कार्यक्रमः क्रियान्वयनार्थं एतानि कार्याणि प्रचालयतु। अधिकांश प्रोग्रामेषु एस्केप बटनाः प्रचलित प्रक्रियायां समापयति। कंट्रोल बटनः अल्टरनेट बटनः क्रिया परिवर्तकः बटनः अस्ति, ये बहुषु प्रोग्रामेषु कार्यं माउस क्रियां वा परिवर्तयति अथवा संबद्धयति। विंडो बटनः विंडोसस्य स्टार्ट मेनूं सक्रियं करोति। अयं बटनः तथैव भवति यथा टास्क बारस्य स्टार्ट बटनः उपरि क्लिक संपादनानन्तरं भवति। संप्रति कीबोर्ड विषये अधिगतम्, इदानीं माउस विषये जानीमः।
माउसः एकः निर्देशकयन्त्रः अस्ति यस्य प्रयोगः कम्प्यूटर स्क्रीन उपरि विद्यमान विषयान् आइकान्सान् निर्दिश्य परस्पर सम्बद्धं स्थापयति। भवान् पश्यति यत् यथा माउस चालयेत् तथैव माउस चालन दिशायाः एकः तीरः स्क्रीन उपरि चलति। अयं तीरः पॉइंटरः कथ्यते। पॉइंटर सहायतया कंप्यूटर प्रक्रियायै डाटा निर्देशं उपलब्धिं करोति। माउस उपरि द्वौ बटनः भवतः दक्षिण बटनः वाम बटनः। माउसस्य उभय बटन मध्ये एकं भ्रमणशील चक्रं भवति यस्य सहाय्येन भवान् प्रलेखं डॉक्यूमेंटं वेव पेजं प्रति स्वगतिं स्थापयिष्यति। माउस द्वारा कानिचन कार्याणि माउसस्य वाम बटनं दावयित्वा स्क्रीनः उपरि प्रोग्राम चयनं भवति। माउसस्य वाम बटनं द्विधा दाबं दत्त्वा क्लिकं कृत्वा प्रोग्रामे प्रवेशः क्रियते। माउसस्य दक्षिण बटन दाबयित्वा इंडेक्स मेनू आगच्छति। भ्रमणशील चक्रं पेजस्य अधः उपरि संपादने सहायं करोति। यथा अन्नात् भूसा अवशिष्ट भागः निकलति अथवा गोधूमं पेषणे ग्राइंडिंग मील प्रोसेसिंग मशीनवत् कार्यं करोति। तथैव कंप्यूटर यंत्रे डाटा संग्रहणाय नियंत्रणाय च सह प्रोसेसिंग डिवाइस कथ्यते। कंप्यूटर प्रोसेसरः सीपीयू प्रोसेसरः क्रियते। पुनः मेमोरी मध्ये अथवा आरएएम मध्ये संरक्षितः भवति। तथैव कंप्यूटरेण सह परिणाम दर्शनाय यंत्र प्रयोगे आगच्छति सह आउटपुट यंत्रम कथ्यते। तथैव कंप्यूटरेण सह परिणाम दर्शनाय यंत्र प्रयोगे आगच्छति सह आउटपुट यंत्रम कथ्यते। मॉनिटरः एकः सामान्य आउटपुट यंत्रम अस्ति। मॉनिटरः स्क्रीनः अस्ति यस्य प्रयोगः आउटपुटाय भवति यथा शब्दः अंकः चित्र दर्शनाय भवन्ति। पटलः द्वि प्रकारेण भवतः कैथोड रे ट्यूब एवं फ्लैट पैनल डिस्प्लेज। प्रिंटरः कंप्यूटरतः प्रसंस्कृत डाटां नयति यः सॉफ्ट कॉपी कथ्यते। अपि च तम अंकीकृत्य बहिर् आनयति सः हार्ड कॉपी कथ्यते। कंप्यूटरे दर्शनयोग्यः चित्रं लेखन सामग्री वा सॉफ्ट कॉपी यदा प्रिंटरतः बहिरागच्छति हार्ड कॉपी कथ्यते। प्रिंटरः त्रय प्रकारेण भवन्ति इंकजेट प्रिंटरः लेजर प्रिंटरः डॉट मैट्रिक्स प्रिंटरः। स्पीकरः उपरि आउटपुट यंत्रं येन वयं ध्वनिं श्रुणुमः स्पीकरं विना वयं गीतं ध्वनि विषयं न श्रोतुं प्रभवामः। हेडफोनम कंप्यूटरतः ध्वनिम आउटपुटम ददाति स्पीकरवत् कर्णेषु संयोज्यते। अत्र एकस्मिन् काले एकः जनः एव श्रोतुं प्रभवति। प्रोजेक्टरः एकः आउटपुट यंत्रं भवति येन चित्रं विषयः वा स्पष्टतया स्क्रीनः उपरि आनीयते। अधिकांशतः प्रयोगः प्रोजेक्टरस्य प्रयोगः सम्मेलने प्रस्तुतीकरणे भवति येन बहवः जनाः एकस्मिन् काले द्रष्टुं प्रभवन्ति। इदानीं वयं विविध इनपुट प्रोसेसिंग आउटपुट डिवाइस विषये अवगतम्। ततः वयं आनंददायक गतिविधौ भागं गृहीष्याम। अग्रजे संगणके एतानि विवरणानि कुत्र स्थितानि? यथा तं मस्तिष्कः आवश्यक पदार्थं स्मरणाय तव सहायं करोति तथैव कंप्यूटरः मेमोरी भवति। कंप्यूटर मेमोरी मध्ये डाटा संचयं करोति। कंप्यूटरस्य मेमोरी द्विविधः भवति प्रारंभिकः मेमोरी अथवा मुख्य मेमोरी अपि द्वितीयकः मेमोरी। प्राथमिक मेमोरी बहु तीक्ष्णः भवति सः रैम कथ्यते। रैम अर्थात रैंडम एक्सेस मेमोरी। कंप्यूटरस्य गतिः रैमः उपरि निर्भराः भवन्ति।
डाटा निर्देशः च मुख्य मेमोरी मध्ये संचितः भवति यत्र प्रोसेसं कृत्वा रिजल्ट प्राप्यते सीपीयू मध्ये पुनः प्राप्तुं शक्यते रैमः एतादृशः मेमोरी भवति यत्र प्रोग्राम संचयं भवति कंप्यूटर गति रैमः उपरि निर्भरः भवति कैश मेमोरी तादृशः मेमोरी भवति यः रैमस्य अंगं भवति अपि च प्रोसेसरस्य समीपं भवति अस्य प्रयोगः प्रोसेसिंग गतिः परिवर्तनाय क्रियते प्राथमिकः मेमोरी स्मीता भवति असीमित डाटा संरक्षणाय द्वितीयकः मेमोरी प्रयुज्यते वस्तुतः कंप्यूटरः द्वितीय मेमोरी उपरि सुरक्षितः डाटा सरलतया प्रोसेसिंग नहि शक्नोति अतः प्रोसेस कृते प्रथमतः रैमः उपरि तस्य अनुकरणं क्रियते कतिपयः द्वितीयकः मेमोरी इत्यस्य कार्यं करोति पेनड्राइवः हार्ड डिस्कः डीवीडी पेनड्राइवः हार्ड डिस्कः डीवीडी द्वितीयकः मेमोरी डिवाइसकः किम् स्मरणपटले एताः स्थिताः कम्प्यूटरः सर्वाः सूचनाः केवल अंकद्वये 01 इत्यत्र संचितं करोति एकः केवल एकः बाइनरी डिजिट अथवा 10 बिट कथ्यति अष्ट बिटस्य समूहे एकः बाइट कथ्यते अस्य सारणी अवलोकयितुं यत् बिट बाइट्स मध्ये सम्बद्धः भवति यः कार्यं संपादनाय हार्डवेयरं नियन्त्रणाय उपयुज्यते सॉफ्टवेयरः उच्यते सॉफ्टवेयरः प्रोग्राम निर्देशस्य योजनाबद्ध क्रम समूहः अस्ति यः कंप्यूटरं निर्दिशति किं कर्तव्यं कथं कर्तव्यम् सॉफ्टवेयरस्य प्रकारः एप्लीकेशन सॉफ्टवेयरः सिस्टम सॉफ्टवेयरः च एप्लीकेशनः सॉफ्टवेयरः तादृशः प्रोग्रामः भवति यः उपयोगं कर्तारं कंप्यूटरे विशेषः कार्यं संपादनाय सहायं करोति माइक्रोसॉफ्ट वर्डः ओपन ऑफिस ड्रो एप्लीकेशनः सॉफ्टवेयरस्य उदाहरणम् अस्ति एप्लीकेशनः अत्र लिखतु सिस्टम सॉफ्टवेयर इत्यत्र साक्षात् रीत्या संपृक्तम् कंप्यूटर संचालनाय ऑपरेटिंग सिस्टमस्य आवश्यकता भवति यः एकः सिस्टम सॉफ्टवेयरः भवति अतः परम् अग्रगमनात् प्राक् अस्मिन् गतिविधि एक्टिविटी मध्ये भागं नयतु गीते सर्वमेतत् अतीव रुचिकरम् अवर्तत मया तु इतः पूर्वं न कदापि सङ्गणकः प्रयुक्तः किम् भवती दर्शयितुं शक्नोति यत् यन्त्रमिदं कथं व्यवस्थापनीयं कथं च सङ्गणकयन्त्रं कार्यं कुरुते अवश्यं पितृभ्यः अहं सर्वं निर्दिशामि सर्वप्रथम अहं कम्प्यूटरस्य विभिन्नानां अङ्गानां परिचयं कारयामि अयं मोनिटरः अस्ति अयं टेलिविजन सदृशः भवति अस्मिन् उपरि आउटपुट दृश्यते अस्य स्क्रीन उपरि आउटपुटस्य अवलोकनं भवति अयं सिस्टम बॉक्स वर्तते अत्र सेंट्रल प्रोसेसिंग यूनिट अर्थात सीपीयू भवति अयं सीपीयू कंप्यूटरस्य मुख्यः मस्तिष्कः भवति अयं कीबोर्डः माउसः अस्ति उभौ इनपुट डिवाइसौ वर्तेते याभ्याम कंप्यूटरे डाटा संरक्षते उभौ इनपुट डिवाइसौ वर्तेते याभ्याम कंप्यूटरे डाटा संरक्षते कंप्यूटर चालनाय सर्वप्रथम तं मेजम उपरि स्थापयतु सिस्टम बॉक्सस्य समीपे मॉनिटरं स्थापयतु सिस्टम बॉक्सस्य पृष्ठभागं अवलोकयतु अत्र डिवाइस संयोजनाय चिह्नमस्ति अयं पोर्टः उच्यते एवम् अनेन प्रकारेण मॉनिटरेण सह सिस्टमस्य संयोजनं भवति सिस्टम बॉक्स वीडियो पोर्टः BGA पोर्टः उच्यते अत्र मॉनिटर संयोजनतारं BGA केवलं उच्यते BGA केवलस्य एक पोर्टेन सह मॉनिटरं योजयति कीबोर्डः द्विप्रकारकः कनेक्टर युक्तः भवति एक PS 2 USB
कनेक्टरः भवति। कीबोर्ड कनेक्टर संपादनाय प्रथमं कनेक्टरं सिस्टमस्य उपयुक्तं पोर्ट योजनीयं भवति। माउस त्रि प्रकारकः कनेक्टरवान भवति। एक पीएफ कनेक्टरः, दो यूएस कनेक्टरः, तीन सीरियल कनेक्टरः भवति। माउसः कनेक्टनाय तस्य कनेक्टरं सिस्टमस्य उपयुक्त पोर्ट योजनीयं भवति। तथैव प्रिंटर योजनाय इच्छति तर्हि तस्य कनेक्टरस्य एतयोः द्वयोः कश्चन एक प्रकारकः भवितुम् अर्हति। समानांतरः पोर्टः अथवा यूएसबी पोर्ट सिस्टमस्य उपयुक्ते पोर्ट योजनीयम्। धन्यवादः गीता। अधुना अहं कंप्यूटर विद्युत बोर्डेन सह कथं योजनीयम्? कंप्यूटर विद्युत प्रवाह तारेन सह आगच्छति। एका तारः सिस्टम यूनिटस्य विद्युत प्रवाह प्लगे, अपरः द्वितीय तारः मॉनिटर पोर्ट प्लगः करणीय। अधुना संगणक यंत्रम् उपयोगयतु। किम् भवति दर्शयिष्यति यत् संगणकस्य पिञ्जः कथम् उद्घाटनीयः? एवम् एतत् कंप्यूटर संचालनाय अधोलिखितं क्रमम् अनुसरतु। प्रथमतः सिस्टम यूनिटः व मॉनिटरस्य अनयोः विद्युत् प्रवाहः कर्तव्यः। सिस्टम यूनिटस्य पावरः बटनं दाबं दत्त्वा ईषत् समयं स्वीकुर्मः। ततः अवलोक्यतु मॉनिटरः उपरि डिस्प्ले आगच्छति। सः बूट स्क्रीनः उच्यते। शनैः शनैः सर्वे सॉफ्टवेयराः आगच्छन्ति। तदा कंप्यूटर प्रयोगाय सन्नद्धः भवतु। धन्यवादः गीते। प्रथमं कंप्यूटरं अवलोकितं, अपितु तस्य प्रयोगं अपि कृतं। कंप्यूटर विषये ज्ञापनाय धन्यवादः। धन्यवादः अग्रजे। एतादृशी सूचनानां कृते किं भवति बहु सूचनार्थं दूरभाष यंत्राणां प्रयोगं विषये वक्तुं शक्नोति? अवश्यं रोहन, अहं वदिष्यामि। हे गीते, अहमपि अस्मिन् विषये अधिगन्तुम् इच्छामि। प्रथमं मोबाइल फोनस्य टैबलेटस्य च विभिन्नांग मध्ये तदुपयोगं कार्यं च जानन्तु। बेसिक मोबाइल फोनः एतादृशं यंत्रमस्ति येन भवान् दूरभाषं करोति, ततः स्वीकरोति, संदेशं लिखित्वा प्रेषयति। आधुनिक मोबाइल फोनः विविधाः, तस्य वैशिष्ट्यानि विविधानि, यथा इंटरनेट प्रयोगः, क्रीडा कैमरा, वीडियो गेमः, मार्गनिर्देशेन प्रणाली अयं फोन स्मार्टफोनः कथ्यते। कतिपये मोबाइल मध्ये द्वौ सिम कार्ड एक सहैव आगच्छतः। असौ ड्यूअल सिम फोनः उच्यते। ड्यूअल सिम फोन मध्ये द्वौ सिम कार्ड आगच्छतः। फोनस्य विभिन्नांगानि अवलोकयतु। गीते, किं त्वं माम् अधिगमयसि यत् फोन मध्ये सिम कार्ड बैटरी कार्यं प्रयुज्यते? सत्यम्, निम्न प्रक्रियाम् अनुसरणं करोति। प्रथमं फोनस्य स्विच ऑफ करोतु, अपि च पृष्ठ कवरं निष्कासयतु। ततः फोनस्य बैटरीं निष्कासयतु। सिम खंड मध्ये सीमं प्रेषयतु। बैटरी कवरं पुनः स्थापयतु। अन्ते बैटरी व कवरं स्थापना अनन्तरं फोनं प्रारंभयतु। धन्यवादः गीता। अहं फोनस्य बैटरी चार्जं संपादनाय समस्याम् अनुभवामि। चिन्ता मास्तु, अधोलिखित प्रक्रियां अनुसरणं करोतु। प्रथमं चार्जरं दिवालः उपरि विद्युत बोर्ड मध्ये स्थापयतु। तदा चार्जरं फोने योजयतु। ईषत् समयं अनन्तरं मोबाइल बैटरी यदा पूर्णं भवति तदा प्रथमं चार्जरं फोनात् अपसरतु, पुनः दिवारस्य विद्युत बोर्डात् अपसरतु। अहं त्वाम् अधिगमयामि यत् फोनस्य बटनः कथं लोकः भवति। अस्माभिः कथं पिञ्जाः पिधेयाः? पितृव्यः, यदा भवान् अधिकसमयपर्यन्तं फोनस्य उपयोगं न करोति
तदा लॉक करणीयं भवति। अस्य प्रक्रिया इत्थं प्रकारः अस्ति। फोन लॉक करणाय मेनूं प्रति गच्छतु, ततः स्टार बटनं प्रबोधयतु। कथञ्च अस्माभिः तद् उद्घाटनीयम्? अस्य उद्घाटनाय फोनस्य ऑन लॉक बटनं स्पृशतु, ततः स्टार बटनं प्रबोधयतु। प्रस्तुतानि पटलानि विषयं कथं द्रष्टुं शक्नुमः? प्रथमं मेनू बटनस्य स्पर्शं करोतु। फोनस्य सर्वे फीचराः दर्शनीयाः भवन्ति। अपि च पृष्ठगमनाय होमं आइकॉन बटनं स्पर्शयतु। पुनः प्रारंभे गमनाय होमं आइकॉन बटनं प्रेषयतु। बेसिक फोनस्य अथवा टच स्क्रीन फोनस्य रिंगटोन परिवर्तनाय अधोलिखिता प्रक्रिया अनुसरणीया। बेसिक फोनाय मेनूं चयनं सेटिंग करोतु। ततः टोनं चित्वा प्रथमं रिंगटोनोपरि गच्छतु। तदा गैलरी उद्घाटनाय गैलरीम उपरि गच्छतु। अत्र कतिपय रिंगटोन सूची आगमिष्यति। ततः स्वेच्छया टोन चयनं करोतु। टच स्क्रीन फोनस्य रिंगटोन परिवर्तनाय प्रक्रिया प्रथमं होम आइकॉनं स्पृशतु। ततः मेनू आइकॉनं स्पृशतु। ततः पर्सनलाइजेशन सेटिंग आइकॉनं स्पृशतु। ततः सेटिंग आइकॉनं स्पृशतु। पुनः प्रोफाइल सेटिंग आइकॉनं स्पृशतु। ततः रिंगटोन नोटिफिकेशनम रिंगटोन आइकॉनं स्पृशतु। ततः रिंगटोन सूची मध्ये गत्वा स्वेच्छया रिंगटोनं स्वीकरोतु। ततः ओके आइकॉनं स्पृशतु। अहं फोने अलार्म सेटिंग कर्तुम इच्छामि। किं प्रातः शीघ्रं अलार्म सेट करणे भवति साहाय्यं करिष्यति? निम्न प्रक्रियया भवान स्वयं करिष्यति। बेसिक फोनाय प्रथमं मेनू मध्ये अनुपयोगं चित्वा अलार्म घड़ी उपरि गन्तव्यम्। ततः अलार्मस्य समय सेटं करणाय सेवं करोतु। यदि भवान अलार्म ध्वनि आवर्तयितुम् इच्छति, तदा आवर्तन क्लिपं चित्वा दिवस चयनं करोतु। पुनः सम्पन्नं करोतु। टच स्क्रीन मध्ये निम्न प्रक्रिया अनुसरणीया। प्रथमं मेनूं स्पृशतु। ततः घटीं। ततः अलार्म समयं सेटं कृत्वा सेव बटनं स्पृशतु।